तीर्थंकर स्तोत्र। आदौ नेमिजिनं नौमि सम्भवं सुविधिं तथा धर्मनाथं महादेवं शान्तिं शान्तिकरं सदा। अनन्तं सुरतं भक्त्या नमिनाथं जिनोत्तमम् अजितं जितकन्दर्पं चन्द्रं चन्द्रसमप्रभम्। आदिनाथं तथा देवं सुपार्श्वं विमलं जिनं मल्लिनाथं गुणोपेतं धनुषां पञ्चविंशतिम्। अरनाथं महावीरं सुमतिं च जगद्गुरुं श्रीपद्मप्रभनामानं वासुपूज्यं सुरैर्नतम्। शीतलं शीतलं लोके श्रेयांसं श्रेयसे सदा कुन्थुनाथं च वामेयं विश्वाभिनन्दनं विभुं। जिनानां नामभिर्बद्धः पञ्चषष्टिसमुद्भव यन्त्रोऽयं राजते यत्र तत्र सौख्यं निरन्तरम्। यस्मिन् गृहे महाभक्त्या यन्त्रोऽयं पूज्यते बुधै भूतप्रेतपिशाचादे भयं तत्र न विद्यते। सकलगुणनिधानं यन्त्रमेनं विशुद्धं हृदयकमलकोशे धीमतां ध्येयरूपं। जयतिलकगुरो श्री सूरिराजस्य शिष्यो वदति सुखनिधानं मोक्षलक्ष्मीं निवासं। वदति सुखनिधानं मोक्षलक्ष्मी निवासम्। इति श्रीतीर्थंकर स्तोत्रं सम्पूर्णम्। सती स्तोत्र। आदौ सती सुभद्रा च पातु पश्चात्तु सुन्दरी ततश्चन्दन बाला च सुलसा च मृगावती। राजीमती ततश्चूला दमयन्ती ततः परं पद्मावती शिवा सीता ब्राह्मी पुनश्च द्रौपदी। कौशल्या च ततः कुन्ती प्रभावती सतीवरा। सतीनामीनयन्त्रोऽयं चतुस्त्रिंशत् समुद्भव। यस्य पार्श्वे सदा यन्त्रो वर्तते तस्य साम्प्रतं भूरि निद्रा न चायाति न यान्ति भूतप्रेतकाः। ध्वजायां नृपतेर्यस्य यन्त्रोऽयं वर्तते सदा तस्य शत्रुभयं नास्ति सङ्ग्रामेस्य जयः सदा। गृहद्वारे सदा यस्य यन्त्रोऽयं ध्रियते वरः कर्मणादिकतन्त्रस्य न स्यात् तस्य पराभव। स्तोत्रं सतीनां सुगुरुप्रसादात् कृतं मयोद्योतमृगाधिपेन। यः स्तोत्रमेतत् पठति प्रभाते स प्राप्नुतेशं सततं मनुष्य। यः स्तोत्रमेतत् पठति प्रभाते स प्राप्नुतेशं सततं मनुष्यः। इति श्रीसतीस्तोत्रं सम्पूर्णम्। आत्मरक्षा स्तोत्र। ॐ परमेष्टि नमस्कारं सारं नवपदात्मकम् आत्मरक्षाकरं वज्रं पञ्जराभं स्मराम्यहम्। ॐ नमो अरिहन्ताणं शिरस्कं शिरसि स्थितम्। ॐ नमो संवसिद्धाणं मुखे मुखपटं वरम्। ॐ नमो आयर्याणं अङ्गरक्षातिशायिनी। ॐ नमो उवज्झायाणं आयुधं हस्तयोर्दृढम्। ॐ नमो लोये संवसाहूणं मोचके पादयो शुभे। एषो पञ्चणमुक्कारो शिलावज्रमयीतले। सवपावपणासनो वप्रो वज्रमयो बहि मङ्गलानां च सव्वेसीं खादिराङ्गारखातिका। स्वाहान्तं च पदं ज्ञेयं पढमं हवै मङ्गलं वप्रोपरि वज्रमयं पिधानं देहरक्षणे। महाप्रभावारक्षेयं क्षुद्रोपद्रवनाशिनी परमेष्टिपदोद्भूता कथिता पूर्वसूरिभिः। यश्चैवं कुरुते रक्षां परमेष्टिपदे सदा तस्य न स्याद्भयं व्याधि राधिश्चापि कदाचन। तस्य न स्याद्भयं व्याधि राधिश्चापि कदाचन। इति श्री आत्मरक्षास्तोत्रं सम्पूर्णम्। ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षराः। शाकिनी भूतवेताला राक्षसा प्रभवन्ति न। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचोरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तु ते। ॐ नरवीर ठः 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 स्वाहा। इति श्री घण्टाकर्णस्तोत्रं सम्पूर्णम्। देवीस्तोत्र। ॐ ह्रीं श्रीं रोहिण्यै नमः। ॐ ह्रीं श्रीं प्रज्ञप्त्यै नमः। ॐ ह्रीं श्रीं वज्रशृङ्खलायै नमः। ॐ ह्रीं श्रीं वज्राङ्कुश्यै नमः। ॐ ह्रीं श्रीं चक्रेश्वर्यै नमः। ॐ ह्रीं श्रीं नरदत्तायै नमः। ॐ ह्रीं श्रीं काल्यै नमः। ॐ ह्रीं श्रीं महाकाल्यै नमः। ॐ ह्रीं श्रीं गौर्यै नमः। ॐ ह्रीं श्रीं गान्धार्यै नमः। ॐ ह्रीं श्रीं महाज्वालायै नमः। ॐ ह्रीं श्रीं मानव्यै नमः। ॐ ह्रीं श्रीं वैरुट्यायै नमः। ॐ ह्रीं श्रीं अक्षुप्तायै नमः। ॐ ह्रीं श्रीं मानस्यै नमः। ॐ ह्रीं श्रीं महामानस्यै नमः स्वाहा। यहि शान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्रणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्वते सुरनरो रगनेत्रहारि निःशेष निर्जित जगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुताचलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपो। नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्बोधरोदरनिरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिनाह्नि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रै। ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु। तेजस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काच शकले किरणाकुलेऽपि। नवकार मंत्र। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सवसाहूणं। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सवसाहूणं। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सवसाहूणं। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सवसाहूणं। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सवसाहूणं। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सवसाहूणं। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये सवसाहूणं। एसो पंचणमोकारो सव पावपणासणो मंगलाणं च सव्वेसिं पढमं हवै मंगलम्। उवसग्गहरं स्तोत्र। उवसग्गहरं पासं पासं वन्दामिकं मघणमुक्कं विसहर विसनिन्नासं मंगलकल्याण आवासं विसहर पुल्लिंगमन्तं कंठे धारे जोसया मणो तस्सग्गहरोगमारे दुट्ठजराजन्ति वसामं। चिट्ठौ दूरे मंतो तुज्झपणामो विबहुफलो होई नरतिर्ये सुविजीवा पावन्ति न दुःखदोहगं। तुह सम्मत्ते लब्धे चिन्तामणिकप्पपायवभ्ये पावन्ति अविघ्नेणं जीवा अयरामरं ठाणं। इयसन्थो महायस भक्तिभरनिभरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिणचन्द। तादेव दिज्जबोहिं भवे भवे पास जिनचंद, भवे भवे पास जिनचंद। उवसग्गहरं पासं पासं वन्दामिकं मघणमुक्कं विसहर विसनिन्नासं मंगलकल्याण आवासं विसहर पुल्लिंगमन्तं कंठे धारे जोसयामणो तस्सग्गहरोगमारे दुट्ठजराजन्ति उवसामं चिट्ठौ दूरे मंतो तुज्झपणामो विबहुफलो होई नरतिरिये सुविजीवा पावन्ति न दुःख दोहग्गं तुह सम्मत्ते लद्धे चिन्तामणिकप्पपायवभ्रह्ये पावन्ति अविघ्नेणं जीवा अयरामरं ठाणम्। इयसन्थुओ महायस भक्तिभर निभरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिनचंद, तादेव दिज्जबोहिं भवे भवे पास जिनचंद, भवे भवे पास जिनचंद। उवसग्गहरं पासं पासं वन्दामिकं मघणमुक्कं विसहर विसनिन्नासं मंगलकल्याण आवासं विसहर पुल्लिंगमन्तं कंठे धारे जोसयामणो तस्सग्गहरोगमारे दुट्ठजराजन्ति उवसामं चिट्ठौ दूरे मंतो तुज्झपणामो विबहुफलो होई नरतिरिये सुविजीवा पावन्ति न दुःख दोहग्गं तुह सम्मत्ते लद्धे चिन्तामणिकप्पपायवभ्रह्ये पावन्ति अविघ्नेणं जीवा अयरामरं ठाणम्। इयसन्थुओ महायस भक्तिभर निभरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिनचंद, तादेव दिज्जबोहिं भवे भवे पास जिनचंद, भवे भवे पास जिनचंद। उवसग्गहरं पासं पासं वन्दामिकं मघणमुक्कं विसहर विसनिन्नासं मंगलकल्याण आवासं विसहर पुल्लिंगमन्तं कंठे धारे जोसयामणो तस्सग्गहरोगमारे दुट्ठजराजन्ति उवसामं चिट्ठौ दूरे मंतो तुज्झपणामो विबहुफलो होई नरतिरिये सुविजीवा पावन्ति न दुःख दोहग्गं तुह सम्मत्ते लद्धे चिन्तामणिकप्पपायवभ्रह्ये पावन्ति अविघ्नेणं जीवा अयरामरं ठाणम्। इयसन्थुओ महायस भक्तिभर निभरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिनचंद, तादेव दिज्जबोहिं भवे भवे पास जिनचंद, भवे भवे पास जिनचंद। उवसग्गहरं पासं पासं वन्दामिकं मघणमुक्कं विसहर विसनिन्नासं मंगलकल्याण आवासं विसहर पुल्लिंगमन्तं कंठे धारे जोसयामणो तस्सग्गहरोगमारे दुट्ठजराजन्ति उवसामं। चिट्ठौ दूरे मंतो तुज्झपणामोवि बहुफलो होई। नरतिरिये सुविजीवा पावन्ति न दुःख दोहगम्। तुह सम्मत्ते लद्धे चिन्तामणि कप्पपाय वभ्रहिये पावन्ति अविघ्नेणं जीवा अयरामरं ठाणम्। इयसन्थुओ महायस भक्तिभर निभरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिणचन्द। तादेव दिज्जबोहिं भवे भवे पास जिणचन्द। भवे भवे पास जिणचन्द। उवसग्गहरं पासं पासं वन्दामिकं मघणमुक्कं विसहर विसनिन्नासं मङ्गलकल्याण आवासं। विसहर पुल्लिङ्गमन्तं कण्ठे धारे जोसयामणो तस्सग्गहरोगमारे दुट्ठजराजन्ति उवसामं। चिट्ठौ दूरे मन्तो तुज्झपणामोवि बहुफलो होई। नरतिरिये सुविजीवा पावन्ति न दुःख दोहगम्। तुह सम्मत्ते लद्धे चिन्तामणि कप्पपाय वभ्रहिये पावन्ति अविघ्नेणं जीवा अयरामरं ठाणम्। इयसन्थुओ महायस भक्तिभर निभरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिणचन्द। तादेव दिज्जबोहिं भवे भवे पास जिणचन्द। भवे भवे पास जिणचन्द। उवसग्गहरं पासं पासं वन्दामिकं मघणमुक्कं विसहर विसनिन्नासं मङ्गलकल्याण आवासं। विसहर पुल्लिङ्गमन्तं कण्ठे धारे जोसयामणो तस्सग्गहरोगमारे दुट्ठजराजन्ति उवसामं। चिट्ठौ दूरे मन्तो तुज्झपणामोवि बहुफलो होई। नरतिरिये सुविजीवा पावन्ति न दुःख दोहगम्। तुह सम्मत्ते लद्धे चिन्तामणि कप्पपाय वभ्रहिये पावन्ति अविघ्नेणं जीवा अयरामरं ठाणम्। इयसन्थुओ महायस भक्तिभर निभरेण हियेण तादेव दिज्जबोहिं भवे भवे पास जिणचन्द। तादेव दिज्जबोहिं भवे भवे पास जिणचन्द। भवे भवे पास जिणचन्द। इति श्री उवसग्गहरं स्तोत्रं सम्पूर्णम्। सन्तिकरं स्तोत्र। सन्तिकरं सन्तिजिणं जगसरणं जय श्रीदायारं समरामि भक्तपालग निर्वाणी गरुडकयसेवम्। ॐ स नमो विप्पोसहि पत्ताणं सन्ति सामि पायाणं झ्रौं स्वाहा मन्तेणं सौवासिवदुरीयहरणाणम्। ॐ सन्ति नमुकारो खेलो सहिमायिलद्धिपत्ताणं सौं ह्रीं नमो सौवो सहि पत्ताणं च देहि सिरिं। वाणी तिहुवण सामिणी सिरिदेवी जखराय गणिपिडगा गहदिसि पाल सुरिंदा सया विरखन्तु जिणभत्ते। रक्षन्तु मम रोहिणी पन्नत्ति वज्रशृङ्खलायसया वज्रङ्कुशि च केसरी नरदत्ता काली महाकाली। गोरीतः गन्धारी महजाला माणवीय वैरुट्टा अच्युता मानसिया महमानसिया देवीयो। जखा गोमुह मह जखा तिमुह जखे सतुम्बरुं कुसुमो मायंगो विजयाजिय बम्भो मणो सुरकुमारो। छम्मुह पयाल किन्नर गरुलो गन्धवतः जखिन्दो कुबेर वरुणो भिउडी गोमेहो पास मायंगो। देवियो चक्केसरी अजिया दुरियारी काली महाकाली अच्चुवसंता जाला सुतारया सोय सिरिवच्छा। चंडा विजयंकुशी पन्नैति निवाणी अच्चुवा धरणी वैरुट्टछुत्त गंधारी अम्बपौमा वै सिद्धा। इयतित्थरक्षणरया अन्ने विसुरासुरीय चौहावी वन्तरजोयिणि पमुहा कुणन्तु रक्षं सयाम्हम्। एवं सुदिट्ठिसुरगण सहियो संघस्स सन्ति जिणचन्दो मज्झविकरे उरक्षं मुनिसुन्दर सूरिथुअमैमा। इय सन्ति नाह सम्मदिट्ठिरक्षं सरैति कालं जो संवो वद्दवरहियो सलहै सुहसं परमं। तव गच्छ गयण दिणयर जुगवर सिरि सोम सुन्दर गुरुणं सुपसाय लब्धगणहर विद्यासिद्धिं भणैसीसो सुपसाय लब्धगणहर विद्यासिद्धिं भणैसीसो। इति श्री सन्तिकर स्तोत्र सम्पूर्णम्। पार्श्ववंदना। ॐ ह्रीं श्रीं तं नः पासनाहं ॐ ह्रीं श्रीं धरणिन्दणमंस्य दुहविनाशं ॐ ह्रीं श्रीं जस्सपभावेण सया ॐ ह्रीं श्रीं नासन्ति वद्दवा बहवे ॐ ह्रीं श्रीं पैसमरन्ताणमणे ॐ ह्रीं श्रीं न होयि वाहिनतं महादुःखम् ॐ ह्रीं श्रीं नामं पिहिमन्तसमम् ॐ ह्रीं श्रीं पयडं न इत्थ सन्देहो ॐ ह्रीं श्रीं जलजलनभयतः सप्पसिह ॐ ह्रीं श्रीं चौरारि सम्भवे क्षिप्पम् ॐ ह्रीं श्रीं जोसमरे पासनाहं पभुम् ॐ ह्रीं श्रीं पुहवीनकयाविकं तस्स ॐ ह्रीं श्रीं क्लीं इहलो गट्ठी परलो गट्ठी ॐ ह्रीं श्रीं जोसमरे पासनाहन्तु ॐ ह्रां ह्रीं ह्रूं रः ग्रां ग्रीं ग्रूं ग्रह ॐ ह्रीं श्रीं तं तः सिज्झै क्षिप्पम् ॐ ह्रीं श्रीं इयनां सरः भगवन्तम् ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ग्रां ग्रीं ग्रूं क्लीं क्लीं कलिकुण्डस्वामिने नमः स्वाहा। मंत्र ॐ हर हुं हः सरसुं सः। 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 ये 11 बार पूर्ण हुआ। श्री तिजय पहुत्त स्तोत्र। तिजय पहुत्त पयासय अट्ठ महापाडिहेरजुत्ताणं समयखित्तठियाणं सरेमि चक्कं जिणिन्दाणं पणवीसाय सिया पनरसपन्नास जिणवरसमूहो नासे उसैल दुर्यं भवियाणं भक्तिजुत्ताणं वीसापणया लाविय तीसापन्नत्तरी जिणवरिंदा गहभुवरखसायिणी घोरुवसग्गं पणासन्तु सत्तरिपणति साविय षट्ठी पंचेव जिणगणो एसो वाही जल जलन हरिकरी चोरारी महाभयं हरौ पणपन्नाय दसेवया पन्नट्ठितहय चैव चालीसा रक्षन्तु मे शरीरं देवासुरपणमिया सिद्धा। ॐ हर हुं हः सरसुं सः हर हुं हः तहय चैव सरसुं सः आलीहिय नाम गभ्भं चक्कं किरसं वो भद्दम्। ॐ रोहिणी पन्नत्ति वज्रसिंहलातहय वज्रंकुसिया चक्केसरि नरदत्ता काली महाकालितः गोरी गंधारी महजाला मानवीय वैरुट्टतः अच्युता मानसी महमानसिया विद्या देवी रक्षन्तु। पञ्चदशकं भूमिषु उपपन्नं सत्तरी जिनाणसयं विविहरणायिवन्नो वसो हियं हरौ दुर्याई। 34 ऐसय जुआ 8 महापाड़ी हेर कै सोहा। तिथय रागय मोहा झाए यौवा पयत्तेणम्। ॐ वरकणय शङ्ख विद्दुमा मरगय घण सन्निहं विगय मोहं। सत्तरिसयं जिनाणं सौवामरपुय्यं वन्दे स्वाहा। ॐ भवण वैवाणवन्तर जोयिसवासी विमानवासीय। जे के विदुट्ठ देवा ते सव्वे उवसमन्तु मम स्वाहा। चन्दनकर्पूरेणं फलैलिहिऊणखालियं पीयं। हे गन्तराय गह भुव सायिणि मुग्गं पणासेयि। इय सत्तरिसयजन्तं सम्मं मन्तं दुवारि पडिलिहियं। दुर्यारि विजयवन्तं निभ्भन्तं निच्चमच्चेह। दुर्यारि विजयवन्तं निभ्भन्तं निच्चमच्चेह। इति श्री तिजयपहुत्तस्तोत्रं सम्पूर्णम्। श्री जिनपंजर स्तोत्र। ॐ ह्रीं श्रीं अर्हं अर्हद्भ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं सिद्धेभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं आचार्येभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं उपाध्यायेभ्यो नमो नमः। ॐ ह्रीं श्रीं अर्हं गौतम स्वामी प्रमुख सर्वसाधुभ्यो नमो नमः। एषः पञ्चनमस्कार सर्वपापक्षयङ्करः मङ्गलानां च सर्वेषां प्रथमं भवति मङ्गलम्। ॐ ह्रीं श्रीं जय विजय अर्हं परमात्मने नमः। कमलप्रभसूरीन्द्रो भाषते जिनपञ्जरम्। एकभक्तोपवासेन त्रिकालं यः पठेदिदं मनोभिलषितं सर्वं फलं स लभते ध्रुवम्। भूषय्या ब्रह्मचर्येण क्रोधलोभविवर्जितः देवताग्रे पवित्रात्मा षण्मासैर्लभते फलम्। अर्हन्तं स्थापयेन्मूर्ध्निं सिद्धं चक्षुर्ललाटके आचार्यं श्रोत्रयोर्मध्ये उपाध्यायं तु घ्राणके। साधुवृन्दं मुखस्याग्रे मनःशुद्धिं विधाय च सूर्यचन्द्रनिरोधेन सुधीः सर्वार्थसिद्धये। दक्षिणे मदनद्वेषी वामपार्श्वे स्थितो जिनः अङ्गसन्धिषु सर्वज्ञः परमेष्ठी शिवङ्करः। पूर्वाशां च जिनो रक्षेत् दाग्नेयीं विजितेन्द्रिय दक्षिणाशां परं ब्रह्म नैऋतिं च त्रिकालवित्। पश्चिमाशां जगन्नाथो वायव्यां परमेश्वरः उत्तरां तीर्थकृत्सर्वा मिशानेऽपि निरञ्जनः। पातालं भगवानर्हन् नाकाशं पुरुषोत्तमः रोहिणी प्रमुखा देव्यो रक्षन्तु सकलं कुलम्। ऋषभो मस्तकं रक्षेत् अजितोऽपि विलोचने सम्भवः कर्णयुगले नासिकां चाभिनन्दनः। ओष्ठौ श्रीसुमती रक्षेत् दन्तान् पद्मप्रभो विभुं जिह्वां सुपार्श्वदेवोऽयं तालु चन्द्रप्रभाभिदः। कण्ठं श्रीसुविधी रक्षेत् हृदयं श्रीसुशीतलः श्रेयांसु बाहुयुगलं वासुपूज्यकरद्वयम्। अङ्गुलिर्विमलो रक्षेत् अनन्तोऽसौ नखानपि श्रीधर्मोऽप्युदरास्थीनि श्रीशान्तिर्नाभिमण्डल। श्रीकुन्थुर्गुह्यकं रक्षेत् अरोलोमकटितटं मल्लिरूरुपृष्ठवंशं जङ्घे च मुनिसुव्रतः। पादाङ्गुलिर्नमी रक्षेत् श्रीनेमिश्चरणद्वयं श्रीपार्श्वनाथ सर्वाङ्गं वर्धमानश्चिदात्मकं। पृथ्वी जलतेजस्क वाय्वाकाशमयं जगत् रक्षेदशेषपापेभ्यो वीतरागो निरञ्जनः। राजद्वारे श्मशाने च सङ्ग्रामे शत्रुसङ्कटे व्याघ्रचौराग्निसर्पादि भूतप्रेतभयाश्रिते। अकाले मरणे प्राप्ते दारिद्र्यापत्समाश्रिते अपुत्रत्वे महादुःखे मूर्खत्वे रोगपीडिते डाकिनी शाकिनीग्रस्ते महाग्रहगणार्दिते नद्युत्तारेध्ववैषम्ये व्यसने चापदि स्मरेत्। प्रातरेव समुत्थाय यः स्मरेज्जिनपञ्जरं तस्य किञ्चिद्भयं नास्ति लभते सुखसम्पदः। जिनपञ्जरनामेदं यः स्मरेदनुवासरं कमलप्रभराजेन्द्र श्रियं स लभते नरः। प्रातः समुत्थाय पठेत् कृतज्ञो यः स्तोत्रमेतद् जिनपञ्जराख्यम् आसादयेत् सः कमलप्रभाख्या लक्ष्मीं मनोवाञ्छितपूरणाय। श्रीरुद्रपल्लीय वरेण्य गच्छेत् देवप्रभाचार्य पदाब्जहंसः। वादीन्द्रचूडा मणिरेश जैनो जीयाद् गुरुश्री कमलप्रभाख्य। वादीन्द्रचूडा मणिरेश जैनो जीयाद् गुरुश्री कमलप्रभाख्य। इति श्री जिनपञ्जरस्तोत्रं सम्पूर्णम्। शान्तिस्तोत्र। विश्वातिशायि महिमा ज्वलत्तेजो विराजितं शान्तिं शान्तिकरं स्तौमि दुरितव्रातशान्तये। षोडशविद्यादेव्योऽपि चतुष्षष्टिसुरेश्वराः ब्रह्मादयश्च सर्वेऽपि यं सेवन्ति कृतादराः। ॐ ह्रीं श्रीं जय विजय ॐ अजय परैरपि ॐ तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु शान्तिं महाजय। न क्वापि व्याधयो देहे न ज्वरा न भगन्धराः कासश्वासादयो नैव बाधन्ते शान्तिसेवनात्। यक्षभूतपिशाचाद्या व्यन्तरा दुष्टमुद्गलाः सर्वेषां यन्तु मे नाथ शान्तिनाथ सुसेवया। सर्वेषां यन्तु मे नाथ शान्तिनाथ सुसेवया। इति श्री शान्तिनाथ स्तोत्रं सम्पूर्णम्। महावीर स्तोत्र। ॐ अरहं श्री महावीर वर्धमान जिनेश्वरः शान्तिं तुष्टिं महापुष्टिं कुरु स्वेष्टं द्रुतं प्रभो। सर्वदेवाधिदेवाय नमो वीराय तायिने ग्रहभूतमहामारीं द्रुतं नाशय नाशय। सर्वत्र कुरु मे रक्षां सर्वोपद्रवनाशत। जयं च विजयं सिद्धिं कुरु शीघ्रं कृपानिधे। त्वन्नामस्मरणाद्देव फलतु मे वाञ्छितं सदा। दूरीभवन्तु पापानि मोहं नाशय वेगतः। ॐ ह्रीं अर्हं महावीर मन्त्रजापेन सर्वदा बुद्धिसागरशक्तीनां प्रादुर्भावो भवेत् ध्रुवम्। बुद्धिसागरशक्तीनां प्रादुर्भावो भवेत् ध्रुवम्। इति महावीरस्तोत्रं सम्पूर्णम्। इति गुरुदेव नित्यनियम सम्पूर्णम्।